या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रा। पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कातङ्कपोलां तुङ्गकुचां। कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं। वाञ्छितलाभाय चन्द्रार्धकृतशेखरं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः।